वयं दृष्टवन्तः यत् सुभद्रा तथा अभिमन्यु अज्ञानवशेन वनस्य अतिथि जातौ। हिडिम्बा भोजनं दत्तवती। भोजनानन्तरं ते सर्वे वार्तालापं कर्तुम् उपविष्टवन्तः। वने कथमागन्तव्यं जातं तत् हिडिम्बा तथा घटोत्कचः ज्ञातवन्तौ। सुभद्रा उक्तवती बलरामः सदृशः अग्रजः वचनपालनं न कृतवान्, अतः अभिमन्युः क्रुद्धः जातः। तदेव कारणात् वयम् अत्र आगतवन्तः। घटोत्कचः उक्तवान्, अहं घटोत्कचः, अहं वचनं ददामि यत् शशिरेखायाः विवाहः अभिमन्युना सह एव भवति। सः अभिमन्यु तथा सुभद्रां गृहीत्वा द्वारकां गतः। तदा शशिरेखायाः विवाहस्य पूर्वकार्याणि एव चलन् आसन्। सः शशिरेखायां गृहीत्वा अभिमन्यु तथा सुभद्रायाः समीपे आगतः। अभिमन्योः विवाहः शशिरेखायाः सह एव जातः। तदा एव पाण्डवानां वनवासः पूर्णः जातः। अधुना एकवर्षम् अज्ञातवासः आसीत्। ते सर्वे विराटदेशे अज्ञातवासं कृतवन्तः। यदा तेषाम् अज्ञातवासः पूर्णः जातः, तदा तु विराटदेशस्य राजा चकितः एव जातः। सः अर्जुनम् उक्तवान् यत् भवान् मम पुत्र्या सह विवाहं करोतु। अर्जुनः उक्तवान्, अहं तु न करोमि, किन्तु मम पुत्रः अभिमन्युः तस्या सह करोति। तर्हि अभिमन्योः द्वितीयः विवाहः उत्तरया सह जातः। नमो नमः।